श्रीरामो रामभद्रश्च रामचन्द्रश्च शश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जित्रो जितमित्रो जनार्दनः विश्वामित्रप्रियो दन्तः शरणत्राणतत्परः बाली प्रमथनो वाग्मी सत्यवाक्सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसल्यः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः तालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्निमहादर्प दालनस्ताटकन्तकः वेदान्तसारवेदात्मा भवरोगस्य भेषजं दूषणत्रिशिरोहतं त्रिमूर्ति त्रिगुणात्मकः विक्रम त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षकधान्वी दण्डकारण्यकर्षणः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितो क्रोधो जितवद्यो जगद्गुरुः ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवाधिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाम्बुजः सर्वदेवस्तुतुः सौम्य ब्रह्मणो मुनिशस्तुः महायोगी महादरः सुग्रीवेष्टितराज्यदः सर्वपुण्याधिकफलः मातृसर्वाघ्नस्सनः आदिपुरुषः परमपुरुषो महापुरुषो एव च पुण्यदयो दयासारः पुराणपुरुषोत्तमः मितवक्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः हेतुकृतिकवारसिः सर्वतीर्थमयो हरिः श्यामङ्गसुन्दरः सुरः पीतवासधनुर्धरः सर्वयज्ञाधिपो योज्वा धरामरणवर्जितः विभीषणप्रतिष्ठाता सर्वपगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः परगपरः सर्वदेवात्मकः परः श्रीरामस्तोत्रं शतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यासु पठतं भक्तिपूर्वकं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीरामो रामभद्रश्च रामचन्द्रश्च शश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जित्रो जितमित्रो जनार्दनः विश्वामित्रप्रियो दन्तः शरणत्राणतत्परः बाली प्रमथनो वाग्मी सत्यवाक्सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसल्यः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः तालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्निमहादर्प दालनस्ताटकन्तकः वेदान्तसारवेदात्मा भवरोगस्य भेषजं दूषणत्रिशिरोहतं त्रिमूर्ति त्रिगुणात्मकः विक्रम त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षकधान्वी
दण्डकारण्यकर्षणः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितो क्रोधो जितवद्यो जगद्गुरुः ऋक्षवानरसङ्घाती चित्रकूटसमश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवाधिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाम्बुजः सर्वदेवस्तुतुः सौम्य ब्रह्मणो मुनिशस्तुः महायोगी महादरः सुग्रीवेष्टितराज्यदः सर्वपुण्याधिकफलः मत्तृसर्वाघ्नस्सनः आदिपुरुषः परमपुरुषो महापुरुषो एव च पुण्यदयो दयासारः पुराणपुरुषोत्तमः मितवक्त्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवदिपूजितः हेतुकृतिकवारसिः सर्वतीर्थमयो हरिः श्यामङ्गसुन्दरः सुरः पीतवासा धनुर्धरः सर्वयज्ञाधिपो योज्वा धरामरणवर्जितः विभीषणप्रतिष्ठाता सर्वपगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परत्परः परेशः पारगपरः सर्वदेवात्मकः परः श्रीरामष्टोत्तरं शतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यासु पठतं भक्तिपूर्वकं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीरामो रामभद्रश्च रामचन्द्रश्च शश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जित्रो जितमित्रो जनार्दनः विश्वामित्रप्रियो दन्तः शरणत्राणतत्परः बाली प्रमथनो वाग्मी सत्यवाक्सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसल्यः खराध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः तालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्निमहादर्प दालनस्ताटकन्तकः वेदान्तसारवेदात्मा भवरोगस्य भेषजं दूषणत्रिशिरोहतं त्रिमूर्ति त्रिगुणात्मकः विक्रम त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोको रक्षकधर्मी दण्डकारण्यकर्षणः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितो क्रोधो जितवद्यो जगद्गुरुः ऋक्षवानरसङ्घाती चित्रकूटसमश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवाधिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाम्बुजः सर्वदेवस्तुतुः सौम्य ब्रह्मणो मुनिशस्तुः महायोगी महादरः सुग्रीवेष्टितराज्यदः सर्वपुण्याधिकफलः मत्तृसर्वाघ्नस्सनः आदिपुरुषः परमपुरुषो महापुरुषो एव च पुण्यदयो दयासारः पुराणपुरुषोत्तमः मितवक्त्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो
धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः हेतुकृतिकवारसिः सर्वतीर्थमयो हरिः श्यामङ्गसुन्दरः सुरः पीतवासः धनुर्धरः सर्वयज्ञाधिपो योज्वा धरामरणवर्जितः विभीषणप्रतिष्ठाता सर्वपगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परस्परः परेशः परगपरः सर्वदेवात्मकः परः श्रीरामष्टोत्तरं शतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यासु पठतं भक्तिपूर्वकं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः।